श्री वाराही देवी स्तुति। ॐ श्री वाराह्यै नमः। ॐ श्री वाराह्यै नमः। ॐ श्री वाराह्यै नमः। अथ ध्यानम्। कृष्णवर्णान्तु वाराहीं महिषस्थां महोदरीं वरदां दण्डिनीं खड्गं बिभ्रतीं दक्षिणे करे खेटपात्राभयान् वामे सूकरास्यां भजाम्यहम्। नमोऽस्तु देवि वाराही जयैकारस्वरूपिणी जपित्वा भूमिरूपेण नमो भगवतः प्रिये। जयक्रोडास्तु वाराही देवि त्वाञ्च नमाम्यहम्। जय वाराहि विश्वेशी मुख्यवाराहि ते नमः। मुख्यवाराहि वन्दे त्वाम् अन्धे अन्धिनि ते नमः। सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः। नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिणि ते नमः। रुन्धे रुन्धिनि वन्दे त्वां नमो देवी तु मोहिनी। स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः। बाह्वोस्तम्भकरी वन्दे चित्तस्तम्भिनि ते नमः। चक्षुस्तम्भिनि त्वां मुख्या स्तम्भिनी ते नमो नमः। जगत्स्तम्भिनि वन्दे त्वां जिह्वास्तम्भनकारिणी। स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनम्। शीघ्रं वश्यं च कुरु ते योग्ने वाचात्मिके नमः। ठचतुष्टयरूपे त्वां शरणं सर्वदा भजे। हुमात्मिके फट्रूपेण जय आज्ञानने शिवे। देहि मे सकलान् कामान् वाराहि जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। किं दुष्करं त्वयि मनोविषयङ्गतायां किं दुर्लभं त्वयि विधानुवदर्चितायां किं दुष्करं त्वयि सकृत्स्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसाम्। ॐ श्री वाराह्यै नमः। ॐ श्री वाराह्यै नमः। ॐ श्री वाराह्यै नमः। श्री वाराही द्वादशनामस्तोत्रम्। अस्य श्री वाराही द्वादशनामस्तोत्रमन्त्रस्य अश्वानन ऋषिः, अनुष्टुप् छन्दः, श्री वाराही देवता, श्री वाराही प्रसादसिद्ध्यर्थं सर्वसङ्कटहरणजपे विनियोगः। हयग्रीव उवाच। शृणु द्वादशनामानि तस्या देव्याः घटोद्भव। यथा कर्णनमात्रेण प्रसन्ना सा भविष्यति। पञ्चमी दण्डनाथा च सङ्केता समयेश्वरी। तथा समयसङ्केता वाराही प्रोतिणी शिवा। वार्ताली च महासेना आज्ञाचक्रेश्वरी तथा। अरिघ्मी चेति सम्प्रोक्तं नाम द्वादशकं मुने। नाम द्वादशकाभिक्या वज्रपञ्जरमध्यगः। सङ्कटे दुःखमाप्नोति न कदाचन मानवः। एतैर्नामभिरभ्रस्थाः सङ्केतां बहुतुष्टुवुः। तेषामनुग्रहार्थाय प्रचचाल च सा पुनः। ॐ श्रीवाराही देव्यै नमः। श्रीवाराही कवचम्। अस्य श्रीवाराही कवचस्य त्रिलोचन ऋषिः, अनुष्टुप् छन्दः, श्रीवाराही देवता। ॐ बीजं, ग्लौं शक्तिः, स्वाहेति कीलकं। मम सर्वशत्रुनाशनार्थे जपे विनियोगः। अथ ध्यानम्। ध्यात्वेन्द्रनीलवर्णाभां चन्द्रसूर्याग्निलोचनां विधिविष्णुहरेन्द्रादिमातृभैरवसेवितां ज्वलन्मणिगणप्रोक्तमकुटामाविलम्बिताम् अस्त्रशस्त्राणि सर्वाणि तत्तत्कार्योचितानि च। एतैः समसैर्विविधं बिभ्रतीं मुसलं हलम्। वाराही देवी कवचं भुक्तिमुक्तिफलप्रदम्। पठेत्त्रिसन्ध्यं रक्षार्थं घोरशत्रुनिवृत्तिदम्। वार्ताली मे शिरः पातु घोराहि फालमुत्तमम्। नेत्रे वराहवदना पातु कर्णौ तथाञ्जनी। घ्रूणं मे रुन्धिनी पातु मुखं मे पातु जम्भिनी। पातु मे मोहिनी जिह्वां स्तम्भिनी कण्ठमादरात्। स्कन्धौ मे पञ्चमी पातु भुजौ महिषवाहना। सिंहारूढा करौ पातु कुचौ कृष्णमृगाञ्चिता। नाभिं च शङ्खिनी पातु पृष्ठदेशे तु चक्रिणी। खड्गं पातु च कट्यां मे मेढ्रं पातु च खेदिनी। गुदं मे क्रोधिनी पातु जघनं स्तम्भिनी तथा। चण्डोच्चण्डश्चोरुयुग्मं जानुनी शत्रुमर्दिनी। जङ्घाद्वयं भद्रकाली महाकाली च गुल्फयोः। पादाद्यङ्गुलिपर्यन्तं पातु चोन्मत्तभैरवी। सर्वाङ्गं मे सदा पातु कालसङ्कर्षणी तथा। युक्तायुक्तस्थितं नित्यं सर्वपापात् प्रमुच्यते। सर्वे समर्थ्य संयुक्ता भक्तं भक्तरक्षणतत्परम्। समस्तदेवता सर्वं सव्यं विष्णोः पुरार्धने। सर्वशत्रुविनाशाय शूलिना निर्मितं पुरा। सर्वभक्तजनाश्रित्या सर्वविद्वेषसंहतिः। वाराही कवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः। तथाविधं भूतगणा न स्पृशन्ति कदाचन। आपदः शत्रुचोरादिग्रहदोषाश्च सम्भवाः। माता पुत्रं यथा वत्सं धेनुः पक्ष्मेव लोचनम्। तथाङ्गमेव वाराही रक्षा रक्षाति सर्वदा। ॐ नमो वाराही देव्यै।